श्री प्रदोष पूजा महिम वर्णनम ब्रह्मा शिवार्चन विधिं विधिभिर्विदित्वा भक्त्या प्रदोष समये शिव पूजनेन पूज्यो भवत्यनुदिनं प्रणवान्वितानि पंचाक्षराणि शिवनाम मनोहराणि वाणी च वाग्भिरमिता वीरभंगुरार्थे प्रस्तौति शंकर पदाम्बुज पूजनं च कृत्वा प्रदोष समयेष्वमरांगनाभिः साकं प्रनृत्यति विभूति पवित्र गात्रा देवास्तावदुमासहाय चरणाम्भोजं प्रदोषे मुहुर् बिल्वाद्यः कुसुमेश्च चन्दनवरेः सम्पूज्य जातोत्सवाः तत्पूजा विरतः कदापि न भवन्त्येवामृता स्वादने को वा स्याद्विरतः प्रमोद विरतः को वा जगन्मण्डले कः प्राणिः गणनाथ नाथ चरणाम्भोजार्चनानादरः सायंकालमवाप्य दुर्लभतरं ब्राह्मण्यमासाद्य च त्यक्त्वा केवलमं त्यजानपि महान् पापाश्रयान् दुरमुखान् दुरवीर्यान् दुरदृष्टकोटिघटितान् जारोपजारोद्भवान् मन्ये मुं पुरुषाधमं नरखरं दुरवीर्यपातोद्भवं पापिष्ठातिवरिष्ठमयपकुलस्त्री योनिगन्धोन्मुखं यः सायं शिवलिङ्गसङ्गरहितः कार्यान्तरव्यापृतः शृङ्गाराधन साधनादि विमुखो भूभाररूपः परं तद्वंशः प्रलयं प्रयाति सहसा तन्नाशकैस्तैर्विना ब्रह्मांड प्रलये प्रदोष समये यः शङ्करानर्चकः तच्चित्तं खलु पीतमनिशं तातोऽपि तस्याधमः तन्माता व्यभिचारिणी शृणुकजा जातापि सारासभे ब्रह्माण्डानि पुनाति शङ्करपरः सायं शिवाराधकः तत्तातः सुकृती सती च जननी तत्सोदरो ब्राह्मणः तत्सन्तान समृद्धिरप्यनुदिनं तस्याभिवृद्धिः सदा सन्तोषैर्धनधान्यदार विभवा यभ्युच्चयः सन्ततं तत्पादाब्जरजः परं शिरसि मे तस्मै नमः सर्वदा यः सायं शिवलिङ्गपूजनतः श्रान्तः प्रणामैर्मुहुः नृत्योत्साहकरः कराद्यभिनयः अत्यादरादादर व्याहारेर्हरशङ्कर स्मरहर त्राहीत्यमन्दोत्सवः सङ्गस्तेन ममास्तु सन्ततमुमाकान्तं प्रदोषेषु यः क्षीराब्दैरभिषिच्य लिङ्गविलयं श्रीचन्दनालेपने बिल्वैरप्यमलैरमन्दविलसद् गन्धैर्मरान्दान्वितैः कुन्दैरर्चयति प्रकृष्टविभवैः कर्पूरदीपादिभिः सत्सङ्गे दिनयापनं भवतु मे यः सायमीशार्चनं ध्यात्वानन्दघनो विभूतिकवचो रुद्राक्षभूषोत्सवः जिह्वा शंकर नाम रूप सुसुधा पूरादरा स्वादन व्यासक्ता शिवलिंग पूजन महोत् साहस्य सायं मुहुः वासः श्यान्मम तस्य मंदिरवरे यः सायमीशार्चना नन्दापारतरंग संगततनुर्भूतिप्रभाभूषितः रुद्राक्षाभरणः प्रतिक्षणमपि श्रीमन्विरूपाक्ष्यमां रक्ष्यं प्रेक्ष्य परीक्ष्य मामकधियां रक्षेति यः संवसेत् पातालेऽप्युरगेश्वर प्रभृतयः श्रीहाटकेशार्चनं सायं संततमेव शान्तहृदयाः
सायं वधू संयुताः धूपैर्दीपगणैश्च चन्दनवरैः पुष्पैर्मन्दैरपि प्राज्याज्ञान्नवरैर्पारमधुरैर्नाट्यादिभिश्चान्वहम् सायंकालशिवार्चनस्य महिमा केनापि न ज्ञायते तस्मादेव विमोहमेत्य बहवः त्यक्त्वा शिवाराधनं कुम्भीपाकमुपेत्य गर्भजनितः क्लेशं च सम्प्राप्यते संसारार्णवमञ्जनैरनुदिनं तिष्ठन्ति बम्बारवे लोके शङ्करसङ्गतिः खलु सदा सायं शिवाराधना ध्यानाय प्रभवत्यवश्यमसकृत तत्सङ्गतेस्तत्फलम् सायस्यास्ति स एव भाग्यनिवः धारः सुराराधितः तत्पादाम्बुजपूजनेन भगवान् भालेक्षणास्तुष्यति आकल्पं यदि धर्मकोटिभिरहोरात्रं च यो नीयतां किं तः सायमुमासहाय चरणां भोजार्चनं चेद्भवेत् पातिव्रत्य समं खलु व्रतमिदं त्यागेस्य किं दुर्भगो न स्यादेव ततः कदापि न परित्याज्यं शिवाराधनं सायंकाल शिवार्चनेन भगवान् तुष्टो यथा शङ्करः तद्वन्नान्यविशेषकारनियमाचारः स तुष्यत्यपि तस्मात् सायमुमासहाय भजनं कृत्वा विमुक्तो भवेत् पापापारमहाम्बुराशिभिरपि प्राप्नोति भाग्यान्यपि ब्रह्मा शिवार्चन विधिं विधिभिर्विदित्वा भक्त्या प्रदोष समये शिवपूजनेन पूज्यो भवत्यनुदिनं प्रणवान्वितानि पञ्चाक्षराणि शिवनाम मनोहराणि वाणी च वाग्भिरमिता वीरभङ्गुरार्थे प्रस्तौति शङ्करपदाम्बुजपूजनं च कृत्वा प्रदोषसमयेष्वमराङ्गनाभिः साकं प्रनृत्यति विभूतिपवित्रगात्रा देवास्तावदुमासहाय चरणाम्भोजं प्रदोषे मुहुर् बिल्वाद्यः कुसुमैश्च चन्दनवरैः सम्पूज्य जातोत्सवाः तत्पूजाविरतः कदापि न भवन्त्येवामृता स्वादने को वा स्याद्विरतः प्रमोदविरतः को वा जगन्मण्डले कः प्राणिः गणनाथ नाथ चरणाम्भोजार्चनानादरः सायंकालमवाप्य दुर्लभतरं ब्राह्मण्यमासाद्य च त्यक्त्वा केवलमं त्यजानपि महान् पापाश्रयान् दुरमुखान् दुरवीर्यान् दुरदृष्टकोटिघटितान् जारोपजारोद्भवान् मन्ये मुं पुरुषाधमं नरखरं दुरवीर्यपातोद्भवं पापिष्ठातिवरिष्ठमयपकुलस्त्री योनिगन्धोन्मुखं यः सायं शिवलिङ्गसङ्गरहितः कार्यान्तरव्यापृतः शृङ्गाराधनसाधनादिविमुखो भूभाररूपः परं तद्वंशः प्रलयं प्रयाति सहसा तन्नाशकैस्तैर्विना ब्रह्माण्डप्रलयः प्रदोषसमये यः शङ्करानर्चकः तच्चित्तं खलु पीतमनिशं तातोऽपि तस्याधमः तन्माताव्यविचारिणी शृणुकजा जातापि सारासभैः ब्रह्माण्डानि पुनाति शङ्करपरः सायं शिवाराधकः तत्तातः सुकृती सती च जननी तत्सोदरो ब्राह्मणः तत्सन्तानसमृद्धिरप्यनुदिनं तस्याभिवृद्धिः सदा सन्तोषैर्धनधान्यदारविभवा द्यभ्युच्चयः सन्ततं
तत्पादाब्जरजः परं शिरसि मे तस्मै नमः सर्वदा। यः सायं शिवलिङ्गपूजनतः श्रान्तः प्रणामैर्मुहुः नृत्योत्साहकरः कराद्यभिनयः अत्यादरादादर व्याहारेर्हरशङ्कर स्मरहर त्राहीत्यमन्दोत्सवः सङ्गस्तेन ममास्तु सन्ततमुमाकान्तं प्रदोषेषु यः क्षीराब्देरविषिच्य लिङ्गविलयं श्रीचन्दनालेपने बिल्वैरप्यमलैरमन्दविलसद् गन्धैरमरान्दान्वितैः कुन्दैरर्चयति प्रकृष्टविभवैः कर्पूरदीपादिभिः सत्सङ्गे दिनयापनं भवतु मे यः सायमीशार्चनं ध्यात्वानन्दघनो विभूतिकवचो रुद्राक्षभूषोत्सवः जिह्वा शङ्करनामरूपसुसुधा पूरादरास्वादना व्यासक्ता शिवलिङ्गपूजनमहोत् साहस्य सायं मुहुः वासः श्यान्मम तस्य मन्दिरवरे यः सायमीशार्चना नन्दापारतरङ्गसङ्गततनुर्भूतिप्रभाभूषितः रुद्राक्षाभरणः प्रतिक्षणमपि श्रीमन्विरूपाक्ष्यमां रक्ष्यं प्रेक्ष्य परीक्ष्य मामकधियां रक्षेति यः संवसेत् पातालेऽप्युरगेश्वर प्रभृतयः श्रीहाटकेशार्चनं सायं सन्ततमेव शान्तहृदयाः सायं वधू संयुताः धूपैर्दीपगणैश्च चन्दनवरैः पुष्पैरमन्दैरपि प्राज्याज्ञान्नवरैरपारमधुरैर्नाट्यादिभिश्चान्वहं सायंकालशिवार्चनस्य महिमा केनापि न ज्ञायते तस्मादेव विमोहमेत्य बहवः त्यक्त्वा शिवाराधनं कुम्भीपाकमुपेत्य गर्भजनितक्लेशं च सम्प्राप्यते संसारार्णवमञ्जनेरनुदिनं तिष्ठन्ति बम्बारवे लोके शङ्करसङ्गतिः खलु सदा सायं शिवाराधना ध्यानाय प्रभवत्यवश्यमसकृत तत्सङ्गतेस्तत्फलम् सायस्यास्ति स एव भाग्यनिवः धारः सुराराधितः तत्पादाम्बुजपूजनेन भगवान् भालेक्षणास्तुष्यति आकल्पं यदि धर्मकोटिभिरहोरात्रं च यो नीयताम् किं तः सायमुमा सहाय चरणां भोजार्चनं चेद्भवेत् पातिव्रत्य समं खलु व्रतमिदं त्यागेस्य किं दुर्भगो न स्यादेव ततः कदापि न परित्याज्यं शिवाराधनं सायंकाल शिवार्चनेन भगवान् तुष्टो यथा शङ्करः तद्वन्नान्यविशेषकारनियमा चारः स तुष्यत्यपि तस्मात् सायमुमा सहाय भजनं कृत्वा विमुक्तो भवेत् पापापारमहाम्बुराशिभिरपि प्राप्नोति भाग्यान्यपि ब्रह्मा शिवार्चनविधिं विधिभिर्विदित्वा भक्त्या प्रदोषसमये शिवपूजनेन पूज्यो भवत्यनुदिनं प्रणवान्वितानि पञ्चाक्षराणि शिवनाम मनोहराणि वाणी च वाग्भिरमिताभिरभङ्गुरार्थे प्रस्तौति शङ्करपदाम्बुजपूजनं च कृत्वा प्रदोषसमयेष्वमराङ्गनाभिः साकं प्रनृत्यति विभूतिपवित्रगात्रा देवास्तावदुमासहाय चरणाम्भोजं प्रदोषे मुहुर् बिल्वाद्यः कुसुमैश्च चन्दनवरैः सम्पूज्य जातोत्सवाः तत्पूजाविरतः कदापि न भवन्त्येवामृता स्वादने
को वा स्याद्विरतः प्रमोदविरतः को वा जगन्मण्डले कः प्राणिः गणनाथ नाथ चरणाम्भोजार्चनानादरः सायंकालमवाप्य दुर्लभतरं ब्राह्मण्यमासाद्य च त्यक्त्वा केवलमं त्यजानपि महान् पापाश्रयान् दुरमुखान् दुरवीर्यान् दुरदृष्टकोटिघटितान् जारोपजारोद्भवान् मन्ये मुं पुरुषाधमं नरखरं दुरवीर्यपातोद्भवं पापिष्ठातिवरिष्ठमयपकुलस्त्री योनिगन्धोन्मुखं यः सायं शिवलिङ्गसङ्गरहितः कार्यान्तरव्यापृतः शृङ्गाराधन साधनादिविमुखो भूभाररूपः परम् तद्वंशः प्रलयं प्रयाति सहसा तन्नाशकैस्तैर्विना ब्रह्माण्ड प्रलये प्रदोष समये यः शङ्करानर्चकः तच्चित्तं खलु पीत्तमनिशं तातोऽपि तस्याधमः तन्माता व्यभिचारिणी शृणुकजा जातापि सारासभे ब्रह्माण्डानि पुनाति शङ्करपरः सायं शिवाराधकः तत्तातः सुकृती सती च जननी तत्सोदरो ब्राह्मणः तत्सन्तानसमृद्धिरप्यनुदिनं तस्याभिवृद्धिः सदा सन्तोषैर्धनधान्यदारविभवा यभ्युच्चयः सन्ततं तत्पादाब्जरजः परं शिरसि मे तस्मै नमः सर्वदा यः सायं शिवलिङ्गपूजनतः श्रान्तः प्रणामैर्मुहुः नृत्योत्साहकरः कराद्यभिनयः अत्यादरादादर व्याहारेर्हरशङ्करस्मरहर त्राहीत्यमन्दोत्सवः सङ्गस्तेन ममास्तु सन्ततमुमाकान्तं प्रदोषेषु यः क्षीराब्देरविषिच्य लिङ्गविलयं श्रीचन्दनालेपने बिल्वैरप्यमलैरमन्दविलसद् गन्धैर्मरान्दान्वितैः कुन्दैरर्चयति प्रकृष्टविभवैः कर्पूरदीपादिभिः सत्सङ्गे दिनयापनं भवतु मे यः सायमीशार्चनं ध्यात्वानन्दघनो विभूतिकवचो रुद्राक्षभूषोत्सवः जिह्वा शङ्करनामरूपसुसुधा पूरादरा स्वादना व्यासक्ता शिवलिङ्गपूजनमहोत् साहस्य सायं मुहुः वासः श्यान्मम तस्य मन्दिरवरे यः सायमीशार्चना नन्दापारतरङ्गसङ्गततनुर्भूतिप्रभाभूषितः रुद्राक्षाभरणः प्रतिक्षणमपि श्रीमन्विरूपाक्ष्यमां रक्ष्यं प्रेक्ष्य परीक्ष्य मामकधियां रक्षेति यः संवसेत् पातालेऽप्युरगेश्वर प्रभृतयः श्रीहाटकेशार्चनं सायं सन्ततमेव शान्तहृदयाः सायं वधू संयुताः धूपैर्दीपगणैश्च चन्दनवरैः पुष्पैरमन्दैरपि प्राज्याज्ञान्नवरैरपारमधुरैर्नाट्यादिभिश्चान्वहम् सायंकालशिवार्चनस्य महिमा केनापि न ज्ञायते तस्मादेव विमोहमेत्य बहवः त्यक्त्वा शिवाराधनं कुम्भीपाकमुपेत्य गर्भजनितः क्लेशं च सम्प्राप्यते संसारार्णवमञ्जनेरनुदिनं तिष्ठन्ति बम्बारवे लोके शङ्करसङ्गतिः खलु सदा सायं शिवाराधना ध्यानाय प्रभवत्यवश्यमसकृत तत्सङ्गतेस्तत्फलं सायस्यास्ति स एव भाग्यनिवहा धारः सुराराधितः तत्पादाम्बुजपूजनेन भगवान्
भालेक्षणास्तुष्यति आकल्पं यदि धर्मकोटिभिरहोरात्रं च यो नीयतां किं तः सायमुमा सहाय चरणां भोजार्चनं चेद्भवेत् पातिव्रत्य समं खलु व्रतमिदं त्यागेस्य किं दुर्भगो न स्यादेव ततः कदापि न परित्याज्यं शिवाराधनं सायंकाल शिवार्चनेन भगवान् तुष्टो यथा शंकरः तद्वन्नान्यविशेषकारनियमाचारः स तुष्यत्यपि तस्मात् सायमुमासहाय भजनं कृत्वा विमुक्तो भवेत् पापापारमहाम्बुराशिभिरपि प्राप्नोति भाग्यान्यपि ब्रह्मा शिवार्चन विधिं विधिभिर्विदित्वा भक्त्या प्रदोष समये शिवपूजनेन पूज्यो भवत्यनुदिनं प्रणवान्वितानि पंचाक्षराणि शिवनाम मनोहराणि वाणी च वाग्भिरमिता वीरभंगुरार्थे प्रस्तौति शंकर पदाम्बुजपूजनं च कृत्वा प्रदोष समयेष्वमरांगनाभिः साकं प्रणृत्यति विभूति पवित्रगात्रा देवास्तावदुमासहाय चरणां भोजं प्रदोषे मुहुर् बिल्वाद्यः कुसुमेश्च चन्दनवरेः सम्पूज्य जातोत्सवाः तत्पूजा विरतः कदापि न भवन्त्येवामृता स्वादने को वा स्याद्विरतः प्रमोदविरतः को वा जगन्मण्डले कः प्राणिः गणनाथ नाथ चरणाम्भोजार्चनानादरः सायंकालमवाप्य दुर्लभतरं ब्राह्मण्यमासाद्य च त्यक्त्वा केवलमं त्यजानपि महान् पापाश्रयान् दुरमुखान् दुरवीर्यान् दुरदृष्टकोटिघटितान् जारोपजारोद्भवान् मन्ये मुं पुरुषाधमं नरखरं दुरवीर्यपातोद्भवं पापिष्ठातिवरिष्ठमयपकुलस्त्री योनिगन्धोन्मुखं यः सायं शिवलिङ्गसङ्गरहितः कार्यान्तरव्यापृतः शृङ्गाराधन साधनादिविमुखो भूभाररूपः परं तद्वंशः प्रलयं प्रयाति सहसा तन्नाशकैस्तैर्विना ब्रह्मांड प्रलये प्रदोष समये यः शंकरानर्चकः तच्चित्तं खलु पीतमनिशं तातोऽपि तस्याधमः तन्माता व्यभिचारिणी शृणुकजा जातापि सारासभे ब्रह्मांडानि पुनाति शंकर परः सायं शिवाराधकः तत्तातः सुकृति सती च जननी तत्सोदरो ब्राह्मणः तत्सन्तान समृद्धिरप्यनुदिनं तस्याभिवृद्धि सदा संतोषैर्धनधान्यदार विभवा यभ्युच्चयः सन्ततं तत्पादाब्जरजः परं शिरसि मे तस्मै नमः सर्वदा यः सायं शिवलिङ्गपूजनतः श्रान्तः प्रणामैर्मुहुः नृत्योत्साहकरः कराद्यभिनयः अत्यादरादादर व्याहारेर्हरशङ्कर स्मरहर त्राहीत्यमन्दोत्सवः सङ्गस्तेन ममास्तु सन्ततमुमाकान्तं प्रदोषेषु यः क्षीराब्देरविषिच्य लिङ्गविलयं श्रीचन्दनालेपने बिल्वैरप्यमलैरमन्दविलसद् गन्धैर्मरान्दान्वितैः कुन्दैरर्चयति प्रकृष्टविभवैः कर्पूरदीपादिभिः सत्सङ्गे दिनयापनं भवतु मे यः सायमीशार्चनं ध्यात्वानन्दघनो विभूतिकवचो
रुद्राक्षभूषोत्सवः जिह्वा शंकर नाम रूप सुसुधा पुरादरा स्वादन व्यासक्ता शिवलिंग पूजन महोत् साहस्य सायं मुहुः वासः श्यान्मम तस्य मंदिरवरे यः सायमीशार्चना नन्दापारतरंग संगत तनुर् भूति प्रभाभूषितः रुद्राक्षाभरणः प्रतिक्षणमपि श्रीमन्विरूपाक्ष्य मां रक्ष्यं प्रेक्ष्य परीक्ष्य मामकधियां रक्षेति यः संवसेत् पातालेऽप्युरगेश्वर प्रभृतयः श्रीहाटकेशार्चनं सायं सन्ततमेव शान्तहृदयाः सायं वधू संयुताः धूपैर्दीपगणैश्च चन्दनवरैः पुष्पैर्मन्दैरपि प्राज्याज्ञान्नवरैर्पारमधुरैर्नाट्यादिभिश्चान्वहं सायंकालशिवार्चनस्य महिमा केनापि न ज्ञायते तस्मादेव विमोहमेत्य बहवः त्यक्त्वा शिवाराधनं कुम्भीपाकमुपेत्य गर्भजनितः क्लेशं च सम्प्राप्यते संसारार्णवमञ्जनेरनुदिनं तिष्ठन्ति बम्बारवे लोके शङ्करसङ्गतिः खलु सदा सायं शिवाराधना ध्यानाय प्रभवत्यवश्यमसकृत तत्सङ्गतेस्तत्फलम् सायस्यास्ति स एव भाग्यनिवः धारः सुराराधितः तत्पादाम्बुजपूजनेन भगवान् भालेक्षणास्तुष्यति आकल्पं यदि धर्मकोटिभिरहोरात्रं च यो नीयताम् किं तः सायमुमासहाय चरणां भोजार्चनं चेद्भवेत् पातिव्रत्य समं खलु व्रतमिदं त्यागेस्य किं दुर्भगो न स्यादेव ततः कदापि न परित्याज्यं शिवाराधनं सायंकाल शिवार्चनेन भगवान् तुष्टो यथा शंकरः तद्वन्नान्यविशेषकारनियमा चारः स तुष्यत्यपि तस्मात् सायमुमासहाय भजनं कृत्वा विमुक्तो भवेत् पापापारमहाम्बुराशिभिरपि प्राप्नोति भाग्यान्यपि ब्रह्मा शिवार्चन विधिं विधिभिर्विदित्वा भक्त्या प्रदोष समये शिवपूजनेन पूज्यो भवत्यनुदिनं प्रणवान्वितानि पंचाक्षराणि शिवनाम मनोहराणि वाणी च वाग्भिरमिताभिरभङ्गुरार्थे प्रस्तौति शङ्करपदाम्बुजपूजनं च कृत्वा प्रदोषसमयेष्वमराङ्गनाभिः साकं प्रनृत्यति विभूति पवित्रगात्रा देवास्तावदुमासहाय चरणाम्भोजं प्रदोषे मुहुर् बिल्वाद्यः कुसुमैश्च चन्दनवरैः सम्पूज्य जातोत्सवाः तत्पूजाविरतः कदापि न भवन्त्येवामृता स्वादने को वा स्याद्विरतः प्रमोदविरतः को वा जगन्मण्डले कः प्राणिः गणनाथ नाथ चरणाम्भोजार्चनानादरः सायंकालमवाप्य दुर्लभतरं ब्राह्मण्यमासाद्य च त्यक्त्वा केवलमं त्यजानपि महान् पापाश्रयान् दुरमुखान् दुरवीर्यान् दुरदृष्टकोटिघटितान् जारोपजारोद्भवान् मन्ये मुं पुरुषाधमं नरखरं दुरवीर्यपातोद्भवं पापिष्ठातिवरिष्ठमयपकुलस्त्री योनिगन्धोन्मुखं यः सायं शिवलिङ्गसङ्गरहितः कार्यान्तरव्यापृतः शृङ्गाराधनसाधनादिविमुखो भूभाररूपः परं
तद्वंशः प्रलयं प्रयाति सहसा तन्नाशकैस्तैर्विना ब्रह्मांड प्रलय प्रदोष समये यः शंकरानर्चकः तच्चित्तं खलु पीत पीतमनिशं तातोऽपि तस्याधमः तन्माता व्यभिचारिणी शृणुकजा जातापि सारासभे ब्रह्मांडानि पुनाति शंकर परः सायं शिवाराधकः तत्तातः सुकृति सती च जननी तत्सोदरो ब्राह्मणः तत्सन्तान समृद्धिरप्यनुदिनं तस्याभिवृद्धि सदा संतोषैर्धनधान्यदार विभवा यभ्युच्चयः सन्ततं तत्पादाब्जरजः परं शिरसि मे तस्मै नमः सर्वदा यः सायं शिवलिंग पूजनतः श्रान्तः प्रणामैर्मुहुः नृत्योत्साहकरः कराद्यभिनयः अत्यादरादादर व्याहारेर्हरशङ्कर स्मरहर त्राहीत्यमन्दोत्सवः सङ्गस्तेन ममास्तु सन्ततमुमाकान्तं प्रदोषेषु यः क्षीराब्देरविषिच्य लिङ्गविलयं श्रीचन्दनालेपने बिल्वैरप्यमलैरमन्दविलसद् गन्धैर्मरान्दान्वितैः कुन्दैरर्चयति प्रकृष्टविभवैः कर्पूरदीपादिभिः सत्सङ्गे दिनयापनं भवतु मे यः सायमीशार्चनं ध्यात्वानन्दघनो विभूतिकवचो रुद्राक्षभूषोत्सवः जिह्वा शंकर नाम रूप सुसुधा पूरादरा स्वादन व्यासक्ता शिवलिंग पूजन महोत् साहस्य सायं मुहुः वासः श्यान्मम तस्य मंदिरवरे यः सायमीशार्चना नन्दापारतरंग संगततनुर्भूतिप्रभाभूषितः रुद्राक्षाभरणः प्रतिक्षणमपि श्रीमन्विरूपाक्ष्यमां रक्ष्यं प्रेक्ष्य परीक्ष्य मामकधियां रक्षेति यः संवसेत् पातालेऽप्युरगेश्वर प्रभृतयः श्रीहाटकेशार्चनं सायं सन्ततमेव शान्तहृदयाः सायं वधू संयुताः धूपैर्दीपगणैश्च चन्दनवरैः पुष्पैरमन्दैरपि प्राज्याज्ञान्नवरैर्पारमधुरैर्नाट्यादिभिश्चान्वहं सायंकाल शिवार्चनस्य महिमा केनापि न ज्ञायते तस्मादेव विमोहमेत्य बहवः त्यक्त्वा शिवाराधनं कुम्भीपाकमुपेत्य गर्भजनितः क्लेशं च सम्प्राप्यते संसारार्णवमञ्जनेरनुदिनं तिष्ठन्ति बम्बारवे लोके शंकर संगतिः खलु सदा सायं शिवाराधना ध्यानाय प्रभवत्यवश्यमसकृत तत्संगतेस्तत्फलं सायस्यास्ति स एव भाग्यनिवहा धारः सुराराधितः तत्पादाम्बुज पूजनेन भगवान् भालेक्षणास्तुष्यति आकल्पं यदि धर्मकोटिभिरहोरात्रं च यो नीयतां किं तैः सायमुमा सहाय चरणां भोजार्चनं चेद्भवेत् पातिव्रत्य समं खलु व्रतमिदं त्यागेस्य किं दुर्भगो न स्यादेव ततः कदापि न परित्याज्यं शिवाराधनं सायंकाल शिवार्चनेन भगवान् तुष्टो यथा शंकरः तद्वन्नान्यविशेषकारनियमाचारः स तुष्यत्यपि तस्मात् सायमुमा सहाय भजनं कृत्वा विमुक्तो भवेत् पापापारमहाम्बुराशिभिरपि प्राप्नोति भाग्यान्यपि ब्रह्मा शिवार्चन विधिं विधिभिर्विदित्वा
भक्त्या प्रदोष समये शिवपूजनेन पूज्यो भवत्यनुदिनं प्रणवान्वितानि पंचाक्षराणि शिवनाम मनोहराणि वाणी च वाग्भिरमिता वीरभंगुरार्थे प्रस्तौति शङ्करपदाम्बुजपूजनं च कृत्वा प्रदोष समयेष्वमराङ्गनाभिः साकं प्रनृत्यति विभूति पवित्रगात्रा देवास्तावदुमासहाय चरणाम्भोजं प्रदोषे मुहुर् बिल्वाद्यः कुसुमेश्च चन्दनवरेः सम्पूज्य जातोत्सवाः तत्पूजा विरतः कदापि न भवन्त्येवामृता स्वादने को वा स्याद्विरतः प्रमोदविरतः को वा जगन्मण्डले कः प्राणिः गणनाथ नाथ चरणाम्भोजार्चनानादरः सायंकालमवाप्य दुर्लभतरं ब्राह्मण्यमासाद्य च त्यक्त्वा केवलमं त्यजानपि महान् पापाश्रयान् दुरमुखान् दुरवीर्यान् दुरदृष्टकोटिघटितान् जारोपजारोद्भवान् मन्ये मुं पुरुषाधमं नरखरं दुरवीर्यपातोद्भवं पापिष्ठातिवरिष्ठमयपकुलस्त्री योनिगन्धोन्मुखं यः सायं शिवलिङ्गसङ्गरहितः कार्यान्तरव्यापृतः शृङ्गाराधन साधनादिविमुखो भूभाररूपः परं तद्वंशः प्रलयं प्रयाति सहसा तन्नाशकैस्तैर्विना ब्रह्मांड प्रलये प्रदोष समये यः शङ्करानर्चकः तच्चित्तं खलु पीत्तमनिशं तातोऽपि तस्याधमः तन्माता व्यभिचारिणी शृणुकजा जातापि सारासभे ब्रह्माण्डानि पुनाति शङ्करपरः सायं शिवाराधकः तत्तातः सुकृती सती च जननी तत्सोदरो ब्राह्मणः तत्सन्तान समृद्धिरप्यनुदिनं तस्याभिवृद्धिः सदा सन्तोषैर्धनधान्यदार विभवा द्यभ्युच्चयः सन्ततं तत्पादाब्जरजः परं शिरसि मे तस्मै नमः सर्वदा यः सायं शिवलिङ्गपूजनतः श्रान्तः प्रणामैर्मुहुः नृत्योत्साहकरः कराद्यभिनयः अत्यादरादादर व्याहारेर्हरशङ्कर स्मरहर त्राहीत्यमन्दोत्सवः सङ्गस्तेन ममास्तु सन्ततमुमाकान्तं प्रदोषेषु यः क्षीराब्देरविषिच्य लिङ्गविलयं श्रीचन्दनालेपने बिल्वैरप्यमलैरमन्दविलसद् गन्धैर्मरान्दान्वितैः कुन्दैरर्चयति प्रकृष्टविभवैः कर्पूरदीपादिभिः सत्सङ्गे दिनयापनं भवतु मे यः सायमीशार्चनं ध्यात्वानन्दघनो विभूतिकवचो रुद्राक्षभूषोत्सवः जिह्वा शङ्करनामरूपसुसुधा पूरादरास्वादना व्यासक्ता शिवलिङ्गपूजनमहोत् साहस्य सायं मुहुः वासः श्यान्मम तस्य मन्दिरवरे यः सायमीशार्चना नन्दापारतरङ्गसङ्गततनुर्भूतिप्रभाभूषितः रुद्राक्षाभरणः प्रतिक्षणमपि श्रीमन्विरूपाक्ष्य मां रक्ष्यं प्रेक्ष्य परीक्ष्य मामकधिया रक्षेति यः संवसेत् पातालेऽप्युरगेश्वर प्रभृतयः श्रीहाटकेशार्चनं सायं सन्ततमेव शान्तहृदयाः सायं वधू संयुताः धूपैर्दीपगणैश्च चन्दनवरे पुष्पैरमन्दैरपि
प्राज्याज्ञान्नवरैर्पारमधुरैर्नाट्यादिभिश्चान्वहं सायंकालशिवार्चनस्य महिमा केनापि न ज्ञायते तस्मादेव विमोहमेत्य बहवः त्यक्त्वा शिवाराधनं कुम्भीपाकमुपेत्य गर्भजनित क्लेशं च सम्प्राप्यते संसारार्णवमञ्जनेरनुदिनं तिष्ठन्ति बम्बारवे लोके शङ्करसङ्गतिः खलु सदा सायं शिवाराधना ध्यानाय प्रभवत्यवश्यमसकृत तत्सङ्गतेस्तत्फलम् सायस्यास्ति स एव भाग्यनिवः धारः सुराराधितः तत्पादाम्बुजपूजनेन भगवान् भालेक्षणास्तुष्यति आकल्पं यदि धर्मकोटिभिरहोरात्रं च यो नीयताम् किं तः सायमुमासहाय चरणां भोजार्चनं चेद्भवेत् पातिव्रत्य समं खलु व्रतमिदं त्यागेस्य किं दुर्भगो न स्यादेव ततः कदापि न परित्याज्यं शिवाराधनं सायंकाल शिवार्चनेन भगवान् तुष्टो यथा शङ्करः तद्वन्नान्यविशेषकारनियमा चारः स तुष्यत्यपि तस्मात् सायमुमासहाय भजनं कृत्वा विमुक्तो भवेत् पापापारमहाम्बुराशिभिरपि प्राप्नोति भाग्यान्यपि ब्रह्मा शिवार्चन विधिं विधिभिर्विदित्वा भक्त्या प्रदोष समये शिवपूजनेन पूज्यो भवत्यनुदिनं प्रणवान्वितानि पंचाक्षराणि शिवनाम मनोहराणि वाणी च वाग्भिरमिताभिरभङ्गुरार्थे प्रस्तौति शङ्करपदाम्बुजपूजनं च कृत्वा प्रदोषसमयेष्वमराङ्गनाभिः साकं प्रनृत्यति विभूतिपवित्रगात्रा देवास्तावदुमासहाय चरणाम्भोजं प्रदोषे मुहुर् बिल्वाद्यः कुसुमेश्च चन्दनवरेः सम्पूज्य जातोत्सवाः तत्पूजाविरतः कदापि न भवन्त्येवामृता स्वादने को वा स्याद्विरतः प्रमोदविरतः को वा जगन्मण्डले कः प्राणिः गणनाथ नाथ चरणाम्भोजार्चनानादरः सायंकालमवाप्य दुर्लभतरं ब्राह्मण्यमासाद्य च त्यक्त्वा केवलमं त्यजानपि महान् पापाश्रयान् दुरमुखान् दुरवीर्यान् दुरदृष्टकोटिघटितान् जारोपजारोद्भवान् मन्ये मुं पुरुषाधमं नरखरं दुरवीर्यपातोद्भवं पापिष्ठातिवरिष्ठमयपकुलस्त्री योनिगन्धोन्मुखं यः सायं शिवलिङ्गसङ्गरहितः कार्यान्तरव्यापृतः शृङ्गाराधनसाधनादिविमुखो भूभाररूपः परं तद्वंशः प्रलयं प्रयाति सहसा तन्नाशकैस्तैर्विना ब्रह्माण्डप्रलयः प्रदोषसमये यः शङ्करानर्चकः तच्चित्तं खलु पीतमनिशं तातोऽपि तस्याधमः तन्माता व्यभिचारिणी शृणुकजा जातापि सारासभे ब्रह्माण्डानि पुनाति शङ्करपरः सायं शिवाराधकः तत्तातः सुकृती सती च जननी तत्सोदरो ब्राह्मणः तत्सन्तान समृद्धिरप्यनुदिनं तस्याभिवृद्धिः सदा सन्तोषैर्धनधान्यदारविभवा यभ्युच्चयः सन्ततं तत्पादाब्जरजः परं शिरसि मे तस्मै नमः सर्वदा
यह सायं शिवलिंग पूजनतः श्रान्तः प्रणामैर्मुहुः नृत्योत्साह करः कराद्यभिनयः अत्यादरादादर व्याहारेर्हर शंकर स्मरहर त्राहीत्यमन्दोत्सवः संगस्तेन ममास्तु संततमुमा कान्तं प्रदोषेषु यः क्षीराब्देरविषिच्य लिङ्गविलयं श्रीचन्दनालेपने बिल्वैरप्यमलैरमन्दविलसद् गन्धैरमरान्दान्विते कुन्दैरर्चयति प्रकृष्टविभवैः कर्पूरदीपादिभिः सत्सङ्गे दिनयापनं भवतु मे यः सायमीशार्चनं ध्यात्वानन्दघनो विभूतिकवचो रुद्राक्षभूषोत्सवः जिह्वा शङ्करनामरूपसुसुधा पूरादरास्वादना व्यासक्ता शिवलिङ्गपूजनमहोत् साहस्य सायं मुहुः वासः श्यान्मम तस्य मन्दिरवरे यः सायमीशार्चना नन्दापारतरङ्गसङ्गततनुर्भूतिप्रभाभूषितः रुद्राक्षाभरणः प्रतिक्षणमपि श्रीमन्विरूपाक्ष्य मां रक्ष्यं प्रेक्ष्य परीक्ष्य मामकधियां रक्षेति यः संवसेत् पातालेऽप्युरगेश्वर प्रभृतयः श्रीहाटकेशार्चनं सायं सन्ततमेव शान्तहृदयाः सायं वधू संयुताः धूपैर्दीपगणैश्च चन्दनवरैः पुष्पैरमन्दैरपि प्राज्याज्ञान्नवरैरपारमधुरैर्नाट्यादिभिश्चान्वहं सायंकालशिवार्चनस्य महिमा केनापि न ज्ञायते तस्मादेव विमोहमेत्य बहवः त्यक्त्वा शिवाराधनं कुम्भीपाकमुपेत्य गर्भजनितक्लेशं च सम्प्राप्यते संसारार्णवमञ्जनेरनुदिनं तिष्ठन्ति बम्बारवे लोके शङ्करसङ्गतिः खलु सदा सायं शिवाराधना ध्यानाय प्रभवत्यवश्यमसकृत तत्सङ्गतेस्तत्फलं सायस्यास्ति स एव भाग्यनिवः धारः सुराराधितः तत्पादाम्बुजपूजनेन भगवान् भालेक्षणास्तुष्यति आकल्पं यदि धर्मकोटिभिरहोरात्रं च यो नीयताम् किं तः सायमुमा सहाय चरणां भोजार्चनं चेद्भवेत् पातिव्रत्य समं खलु व्रतमिदं त्यागेस्य किं दुर्भगो न स्यादेव ततः कदापि न परित्याज्यं शिवाराधनं सायंकाल शिवार्चनेन भगवान् तुष्टो यथा शङ्करः तद्वन्नान्यविशेषकारनियमा चारः स तुष्यत्यपि तस्मात् सायमुमा सहाय भजनं कृत्वा विमुक्तो भवेत् पापापारमहाम्बुराशिभिरपि प्राप्नोति भाग्यान्यपि ब्रह्मा शिवार्चन विधिं विधिभिर्विदित्वा भक्त्या प्रदोष समये शिवपूजनेन पूज्यो भवत्यनुदिनं प्रणवान्वितानि पञ्चाक्षराणि शिवनाम मनोहराणि वाणी च वाग्भिरमिताभिरभङ्गुरार्थे प्रस्तौति शङ्करपदाम्बुजपूजनं च कृत्वा प्रदोषसमयेष्वमराङ्गनाभिः साकं प्रनृत्यति विभूतिपवित्रगात्रा देवास्तावदुमासहाय चरणाम्भोजं प्रदोषे मुहुर् बिल्वाद्यः कुसुमैश्च चन्दनवरैः सम्पूज्य जातोत्सवाः तत्पूजाविरतः कदापि न भवन्त्येवामृता स्वादने को वा स्याद्विरतः प्रमोदविरतः को वा जगन्मण्डले
कह प्राणी गणनाथ नाथ चरणाम्भोजार्चनानादरः सायंकालमवाप्य दुर्लभतरं ब्राह्मण्यमासाद्य च त्यक्त्वा केवलमं त्यजानपि महान् पापाश्रयान् दुरमुखान् दुरवीर्यान् दुरदृष्टकोटिघटितान् जारोपजारोद्भवान् मन्ये मुं पुरुषाधमं नरखरं दुरवीर्यपातोद्भवं पापिष्ठातिवरिष्ठमयपकुलस्त्री योनिगन्धोन्मुखं यः सायं शिवलिङ्गसङ्गरहितः कार्यान्तरव्यापृतः शृङ्गाराधन साधनादि विमुखो भूभाररूपः परं तद्वंशः प्रलयं प्रयाति सहसा तन्नाशकैस्तैर्विना ब्रह्मांड प्रलये प्रदोष समये यः शङ्करानर्चकः तच्चित्तं खलु पीत्तमनिशं तातोऽपि तस्याधमः तन्माता व्यभिचारिणी शृणुकजा जातापि सारासभे ब्रह्माण्डानि पुनाति शङ्करपरः सायं शिवाराधकः तत्तातः सुकृती सती च जननी तत्सोदरो ब्राह्मणः तत्सन्तान समृद्धिरप्यनुदिनं तस्याभिवृद्धिः सदा सन्तोषैर्धनधान्यदार विभवा द्यभ्युच्चयः सन्ततं तत्पादाब्जरजः परं शिरसि मे तस्मै नमः सर्वदा यः सायं शिवलिङ्गपूजनतः श्रान्तः प्रणामैर्मुहुः नृत्योत्साहकरः कराद्यभिनयः अत्यादरादादर व्याहारेर्हरशङ्कर स्मरहर त्राहीत्यमन्दोत्सवः सङ्गस्तेन ममास्तु सन्ततमुमाकान्तं प्रदोषेषु यः क्षीराब्देरविषिच्य लिङ्गविलयं श्रीचन्दनालेपने बिल्वैरप्यमलैरमन्दविलसद् गन्धैर्मरान्दान्वितैः कुन्दैरर्चयति प्रकृष्टविभवैः कर्पूरदीपादिभिः सत्सङ्गे दिनयापनं भवतु मे यः सायमीशार्चनं ध्यात्वानन्दघनो विभूतिकवचो रुद्राक्षभूषोत्सवः जिह्वा शङ्करनामरूपसुसुधा पूरादरास्वादन व्यासक्ता शिवलिङ्गपूजनमहोत् साहस्य सायं मुहुः वासः स्यान्मम तस्य मन्दिरवरे यः सायमीशार्चना नन्दापारतरङ्गसङ्गततनुर्भूतिप्रभाभूषितः रुद्राक्षाभरणः प्रतिक्षणमपि श्रीमन्विरूपाक्ष्य मां रक्ष्यं प्रेक्ष्य परीक्ष्य मामकधियां रक्षेति यः संवसेत् पातालेऽप्युरगेश्वर प्रभृतयः श्रीहाटकेशार्चनं सायं सन्ततमेव शान्तहृदयाः सायं वधू संयुताः धूपैर्दीपगणैश्च चन्दनवरैः पुष्पैर्मन्दैरपि प्राज्याज्ञान्नवरैर्पारमधुरैर्नाट्यादिभिश्चान्वहं सायंकालशिवार्चनस्य महिमा केनापि न ज्ञायते तस्मादेव विमोहमेत्य बहवः त्यक्त्वा शिवाराधनं कुम्भीपाकमुपेत्य गर्भजनितक्लेशं च सम्प्राप्यते संसारार्णवमञ्जनेरनुदिनं तिष्ठन्ति बम्बारवे लोके शङ्करसङ्गतिः खलु सदा सायं शिवाराधना ध्यानाय प्रभवत्यवश्यमसकृत तत्सङ्गतेस्तत्फलं सायस्यास्ति स एव भाग्यनिवः धारः सुराराधितः तत्पादाम्बुजपूजनेन भगवान्
भाले क्षणास्तुष्यति आकल्पं यदि धर्मकोटिभिरहोरात्रं च यो नीयतां किं तः सायमुमा सहाय चरणां भोजार्चनं चेद्भवेत् पातिव्रत्य समं खलु व्रतमिदं त्यागेस्य किं दुर्भगो न स्यादेव ततः कदापि न परित्याज्यं शिवाराधनं सायंकाल शिवार्चनेन भगवान् तुष्टो यथा शंकरः तद्वन्नान्य विशेष कारणीयमा चारः सतुष्यत्यपि तस्मात् सायमुमा सहाय भजनं कृत्वा विमुक्तो भवेत् पापापारमहाम्बुराशिभिरपि प्राप्नोति भाग्यान्यपि ब्रह्मा शिवार्चन विधिं विधिभिर्विदित्वा भक्त्या प्रदोष समये शिवपूजनेन पूज्यो भवत्यनुदिनं प्रणवान्वितानि पंचाक्षराणि शिवनाम मनोहराणि वाणी च वाग्भिरमिता वीरभंगुरार्थे प्रस्तौति शंकर पदाम्बुजपूजनं च कृत्वा प्रदोष समयेष्वमरांगनाभिः साकं प्रनृत्यति विभूति पवित्रगात्रां देवास्तावदुमा सहाय चरणाम्भोजं प्रदोषे मुहुर् बिल्वाद्यः कुसुमेश्च चन्दनवरेः सम्पूज्य जातोत्सवाः तत्पूजा विरतः कदापि न भवन्त्येवामृता स्वादने को वा स्याद्विरतः प्रमोदविरतः को वा जगन्मण्डले कः प्राणिः गणनाथ नाथ चरणाम्भोजार्चनानादरः सायंकालमवाप्य दुर्लभतरं ब्राह्मण्यमासाद्य च त्यक्त्वा केवलमं त्यजानपि महान् पापाश्रयान् दुरमुखान् दुरवीर्यान् दुरदृष्टकोटिघटितान् जारोपजारोद्भवान् मन्ये मुं पुरुषाधमं नरखरं दुरवीर्यपातोद्भवं पापिष्ठातिवरिष्ठमयपकुलस्त्री योनिगन्धोन्मुखं यः सायं शिवलिङ्गसङ्गरहितः कार्यान्तरव्यापृतः शृङ्गाराधन साधनादिविमुखो भूभाररूपः परं तद्वंशः प्रलयं प्रयाति सहसा तन्नाशकैस्तैर्विना ब्रह्मांड प्रलये प्रदोष समये यः शंकरानर्चकः तच्चित्तं खलु पीत पीतमनिशं तातोऽपि तस्याधमः तन्माता व्यभिचारिणी शृणुकजा जातापि सारासभे ब्रह्मांडानि पुनाति शंकर परः सायं शिवाराधकः तत्तातः सुकृति सती च जननी तत्सोदरो ब्राह्मणः तत्सन्तान समृद्धिरप्यनुदिनं तस्याभिवृद्धि सदा संतोषैर्धनधान्यदार विभवा द्यभ्युच्चयः संततं तत्पादाब्जरजः परं शिरसि मे तस्मै नमः सर्वदा यः सायं शिवलिंग पूजनतः श्रान्तः प्रणामैर्मुहुः नृत्योत्साहकरः कराद्यभिनयः अत्यादरादादर व्याहारेर्हरशंकर स्मरहर त्राहीत्यमन्दोत्सवः संगस्तेन ममास्तु संततमुमाकान्तं प्रदोषेषु यः क्षीराब्देरविषिच्य लिङ्गविलयं श्रीचन्दनालेपने बिल्वैरप्यमलैरमन्दविलसद् गन्धैरमरान्दान्वितैः कुन्दैरर्चयति प्रकृष्टविभवैः कर्पूरदीपादिभिः सत्सङ्गे दिनयापनं भवतु मे यः सायमीशार्चनं ध्यात्वानन्दघनो विभूतिकवचो
रुद्राक्षभूषोत्सवः जिह्वा शंकर नाम रूप सुसुधा पुरादरा स्वादन व्यासक्ता शिवलिंग पूजन महोत् साहस्य सायं मुहुः वासः श्यान्मम तस्य मंदिरवरे यः सायमीशार्चना नन्दापारतरंग संगत तनुर् भूति प्रभाभूषितः रुद्राक्षाभरणः प्रतिक्षणमपि श्रीमन्विरूपाक्ष्य मां रक्षं प्रेक्ष्य परीक्ष्य मामकधियां रक्षेति यः संवसेत् पातालेऽप्युरगेश्वर प्रभृतयः श्रीहाटकेशार्चनं सायं सन्ततमेव शान्तहृदयाः सायं वधू संयुताः धूपैर्दीपगणैश्च चन्दनवरैः पुष्पैरमन्दैरपि प्राज्याज्ञान्नवरैरपारमधुरैर्नाट्यादिभिश्चान्वहं सायंकालशिवार्चनस्य महिमा केनापि न ज्ञायते तस्मादेव विमोहमेत्य बहवः त्यक्त्वा शिवाराधनं कुम्भीपाकमुपेत्य गर्भजनित क्लेशं च सम्प्राप्यते संसारार्णवमञ्जनेरनुदिनं तिष्ठन्ति बम्बारवे लोके शंकर संगतिः खलु सदा सायं शिवाराधना ध्यानाय प्रभवत्यवश्यमसकृत तत्संगतेस्तत्फलम् सायस्यास्ति स एव भाग्यनिवः धारः सुराराधितः तत्पादाम्बुज पूजनेन भगवान् भालेक्षणास्तुष्यति आकल्पं यदि धर्मकोटिभिरहोरात्रं च यो नीयताम् किं तः सायमुमा सहाय चरणां भोजार्चनं चेद्भवेत् पातिव्रत्य समं खलु व्रतमिदं त्यागेस्य किं दुर्भगो न स्यादेव ततः कदापि न परित्याज्यं शिवाराधनं सायंकाल शिवार्चनेन भगवान् तुष्टो यथा शंकरः तद्वन्नान्यविशेषकारनियमा चारः स तुष्यत्यपि तस्मात् सायमुमा सहाय भजनं कृत्वा विमुक्तो भवेत् पापापारमहाम्बुराशिभिरपि प्राप्नोति भाग्यान्यपि ब्रह्मा शिवार्चन विधिं विधिभिर्विदित्वा भक्त्या प्रदोष समये शिवपूजनेन पूज्यो भवत्यनुदिनं प्रणवान्वितानि पंचाक्षराणि शिवनाम मनोहराणि वाणी च वाग्भिरमिताभिरभङ्गुरार्थे प्रस्तौति शङ्करपदाम्बुजपूजनं च कृत्वा प्रदोषसमयेष्वमराङ्गनाभिः साकं प्रनृत्यति विभूति पवित्रगात्रा देवास्तावदुमासहाय चरणाम्भोजं प्रदोषे मुहुर् बिल्वाद्यः कुसुमैश्च चन्दनवरैः सम्पूज्य जातोत्सवाः तत्पूजाविरतः कदापि न भवन्त्येवामृता स्वादने को वा स्याद्विरतः प्रमोदविरतः को वा जगन्मण्डले कः प्राणिः गणनाथ नाथ चरणाम्भोजार्चनानादरः सायंकालमवाप्य दुर्लभतरं ब्राह्मण्यमासाद्य च त्यक्त्वा केवलमं त्यजानपि महान् पापाश्रयान् दुरमुखान् दुरवीर्यान् दुरदृष्टकोटिघटितान् जारोपजारोद्भवान् मन्ये मुं पुरुषाधमं नरखरं दुरवीर्यपातोद्भवं पापिष्ठातिवरिष्ठमयपकुलस्त्री योनिगन्धोन्मुखं यः सायं शिवलिङ्गसङ्गरहितः कार्यान्तरव्यापृतः शृङ्गाराधन साधनादिविमुखो भूभाररूपः परं
तद्वंशः प्रलयं प्रयाति सहसा तन्नाशकैस्तैर्विना ब्रह्मांड प्रलये प्रदोष समये यः शंकरानर्चकः तच्चित्तं खलु पीत पीतमनिशं तातोऽपि तस्याधमः तन्माता व्यभिचारिणी शृणुकजा जातापि सारासभे ब्रह्मांडानि पुनाति शंकर परः सायं शिवाराधकः तत्तातः सुकृति सती च जननी तत्सोदरो ब्राह्मणः तत्सन्तान समृद्धिरप्यनुदिनं तस्याभिवृद्धि सदा संतोषैर्धनधान्यदार विभवा यभ्युच्चयः सन्ततम् तत्पादाब्जरजः परं शिरसि मे तस्मै नमः सर्वदा यः सायं शिवलिंग पूजनतः श्रान्तः प्रणामैर्मुहुः नृत्योत्साहकरः कराद्यभिनयः अत्यादरादादर व्याहारेर्हरशंकर स्मरहर त्राहीत्यमन्दोत्सवः संगस्तेन ममास्तु संततमुमाकान्तं प्रदोषेषु यः क्षीराब्देरविषिच्य लिङ्गविलयं श्रीचन्दनालेपने बिल्वैरप्यमलैरमन्दविलसद् गन्धैर्मरान्दान्वितैः कुन्दैरर्चयति प्रकृष्टविभवैः कर्पूरदीपादिभिः सत्सङ्गे दिनयापनं भवतु मे यः सायमीशार्चनं ध्यात्वानन्दघनो विभूतिकवचो रुद्राक्षभूषोत्सवः जिह्वा शंकर नाम रूप सुसुधा पूरादरा स्वादना व्यासक्ता शिवलिंग पूजन महोत् साहस्य सायं मुहुः वासः श्यान्मम तस्य मंदिरवरे यः सायमीशार्चना नन्दापारतरंग संगततनुर्भूतिप्रभाभूषितः रुद्राक्षाभरणः प्रतिक्षणमपि श्रीमन्विरूपाक्ष्यमां रक्ष्यं प्रेक्ष्य परीक्ष्य मामकधियां रक्षेति यः संवसेत् पातालेऽप्युरगेश्वर प्रभृतयः श्रीहाटकेशार्चनं सायं सन्ततमेव शान्तहृदयाः सायं वधू संयुताः धूपैर्दीपगणैश्च चन्दनवरैः पुष्पैर्मन्दैरपि प्राज्याज्ञान्नवरैर्पारमधुरैर्नाट्यादिभिश्चान्वहं सायंकाल शिवार्चनस्य महिमा केनापि न ज्ञायते तस्मादेव विमोहमेत्य बहवः त्यक्त्वा शिवाराधनं कुम्भीपाकमुपेत्य गर्भजनितः क्लेशं च सम्प्राप्यते संसारार्णवमञ्जनेरनुदिनं तिष्ठन्ति बम्बारवे लोके शंकर संगतिः खलु सदा सायं शिवाराधना ध्यानाय प्रभवत्यवश्यमसकृत तत्संगतेस्तत्फलं सायस्यास्ति स एव भाग्यनिवः धारः सुराराधितः तत्पादाम्बुज पूजनेन भगवान् भालेक्षणास्तुष्यति आकल्पं यदि धर्मकोटिभिरहोरात्रं च यो नीयतां किं तैः सायमुमासहाय चरणां भोजार्चनं चेद्भवेत् पातिव्रत्य समं खलु व्रतमिदं त्यागेस्य किं दुर्भगो न स्यादेव ततः कदापि न परित्याज्यं शिवाराधनं सायंकाल शिवार्चनेन भगवान् तुष्टो यथा शंकरः तद्वन्नान्यविशेषकारनियमाचारः स तुष्यत्यपि तस्मात् सायमुमासहाय भजनं कृत्वा विमुक्तो भवेत् पापापारमहाम्बुराशिभिरपि प्राप्नोति भाग्यान्यपि।